अक्षरासुतया मेधायं तन्त्रेषु जयन्मनः ऐवीं मेधा सरस्वती सामा मेधा सुतभिर्युषः स्वाहा मेधा सुतभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा परमं पदं विश्वतः परमान् नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म त्वन्नारायणः परः नारायण परो ध्याताध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाभ्यतोमुखम् अधोनिष्ट्यावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भागे विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भक्त्याकोशसन्निभम् तस्यान्ते सुशिवगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजं तिष्ठन्नाहारमजरः कविः गिर्यगोर्ध्वमदश्याये रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखामणियोऽव्यवस्थितः नीलतो यतमभ्यस्ताद्विद्युल्लेखे बभास्वरा नीवारशूकवत्तन्वी पीताभास्वव्यणूपमा तस्याश्रिताया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।